ॐ दत्तात्रेयस्तोत्रं जटाधरं पाण्डुरङ्गं शूलहस्तं प्रपानिधि सर्वरोगहरं देवन् दत्तात्रेयमहं भजे विनियो अस्य श्रीदत्तात्रेयस् स्रोतमन्त्रस्य भगवान नारद ऋषि अनुष्टुप छंदः श्री परमात्मा देवता श्रीदत्त दत्त जपे विनियोगः जगत्पत्ति उत्पत्ति कर्ते च तिथि संवार हेतुवे भवपाश विमुक्ताय दत्तात्रेय नमोऽस्तु ते जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरदयामूर्ते दत्तात्रेयमहं भजे कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेयमहं भजे ह्रस्वदीर्घकृशस्तुल नामगोत्रविवर्जित पञ्चभूतप्रदीप्ताय दत्तात्रेयमहं भजे यज्ञभोत्रे च यज्ञाय यज्ञरूपधराय च यज्ञप्रियाय सिद्ध्याय दत्तात्रेय नमोऽस्तु ते आदौ ब्रह्मा मध्ये विष्णु अनन्ते देवस्य दाशिवः मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते भोगालयाय भोगाय योग्ययोग्याय धारिणी जितेन्द्रियजितज्ञाय दत्तात्रेय नमोऽस्तु ते दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितपरब्रह्मा दत्तात्रेय नमोऽस्तु ते जम्बुदीपे महाक्षेत्रे मातापुरनिवासिने जयमानशतान् देव दत्तात्रेय नमस्तुते भिभक्षाठनुग्रहे ग्रामे पात्रं करे नानास्वादमयि भिक्षा दत्तात्रेय नमोऽस्तु ते ब्रह्मज्ञानमयी मुद्रा वस्त्रे आकाशभूतले प्रज्ञानधनबोधाय दत्तात्रेय नमोऽस्तु ते अवधूतसदानन्द परब्रह्मास्वरूपिणी विदेह रूपाय दत्तात्रेय नमोऽस्तु ते सत्यरूप सदाचार सत्यधर्मपरायण सत्याश्रय सत्या परोक्षाय दत्तात्रेयमहं भजे शूलहस्तगदापाणि वनमाला वनमालासुकन्धर यज्ञसूत्रधर ब्रह्मन् दत्तात्रेयमहं भजे चराक्षरस्वरूपाय परात्परत्तराय च दत्तमुक्तिपरस्रोतं दत्तात्रेयमहं भजे लक्ष्मीश दत्त, दत्त स्वात्मस्वरूपिणी गुणनिर्गुणरूपाय दत्तात्रेयमहं भजे शत्रुनाशकरं स्तोतं ज्ञानविज्ञानदायकं सर्वपापं क्षमं याति दत्तात्रेय नमो नमः इदं श्रोतं महद्दिव्यं दत्तप्रत्यक्षकारकं दत्तात्रेयप्रसादाय नारदेन प्रकीर्तितं श्रीनारदपुराणे नारदकृतं दत्तात्रेयस्तोत्रम् सम्पूर्णम्